व्याख्या मुद्रां करसरसिजये पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदया सज्जनाः। एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य प्रथमपादस्य तत्रापि एको गोत्रे इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने एतद्विषये तत्र यद् व्याख्यानं जातं तत्र अयमेव विचारः प्राधान्येन तत्र विहितः यत् एको गोत्रे इति सूत्रस्य किं प्रयोजनम् इति तद्विषये एव सर्वं विवेचनं जातम्। अद्यापि तत्प्रयोजनविषये एव अग्रे विचारः प्रवर्तते। अत्र विचारः भवति, यतोहि अत्र पक्षद्वयं विचारविषयः। अत्र अर्थस्य विषये तत्र विचारः प्रत्ययविषये वा विचारः इति अत्र पक्षद्वयं स्थितं वर्तते। तो अत्र अवतरणं भवति द्वितीये पक्षे सूत्रप्रयोजनविषये। अथ सर्वेषु अपत्ययुक्तेषु किम् अनेन क्रियते एको गोत्रे इति सूत्रे। सर्वेषु अपत्ययुक्तेषु यथा पूर्वमेव उक्तं तत्र अपत्यार्थाः तत्र त्रयः भवन्ति: अनन्तरापत्यं, गोत्रापत्यं, युवापत्यम्। तद्विषये अयं विचारः प्रवर्तते। अतः सर्वेषु अपत्ययुक्तेषु किम् अनेन अर्थात एको गोत्रे इति सूत्रेण किं क्रियते। वार्तिकमत्र अवतार्यते सर्वेषाम् अपत्ययोगात् प्रत्ययान्तात् गोत्रे प्रतिषेधार्थम् एकः गोत्रे एको गोत्रे इति सूत्रम्। अर्थात सर्वेषाम् अपत्ययोगात्, यदा सर्वे अपत्यार्थाः तत्र कथिताः सन्ति तर्हि अनन्तरापत्यार्थे यः प्रत्ययान्तः शब्दः, गोत्र प्रत्ययान्त गोत्र अर्थे गोत्रापत्य विषये यः प्रत्ययान्त शब्दः, एवं युवापत्य विषये यः प्रत्ययान्त शब्दः। तत्र प्रत्ययान्तात् गोत्रे प्रतिषेधात्, गोत्र प्रत्ययान्तात् तत्र एकः गोत्र प्रत्ययः भवति, अन्ये प्रत्ययः न भवन्तु इति विषये एको गोत्रे सूत्रं कृतं वर्तते। सर्वेषाम् अपत्ययोगात् प्रत्ययान्तात् गोत्रे प्रतिषेधार्थः, अर्थात् गोत्रे एकः एव प्रत्ययः भवति इति एकगोत्रे इति सूत्रेण तादृशः नियमः क्रियते। तत्र प्रश्नः भवति, अस्ति प्रयोजनम् एतस्य सूत्रस्य प्रयोजनं वर्तते वा? प्रश्नः भवति। अत्रापि भवतः सन्देहः किं तर्हि उच्यते एतत् सूत्रस्य तत्र आवश्यकता नास्ति। कथमिति?
तत्र न ज्ञायते कः एकः भवति यतो हि एको गोत्रे इति भवान् कथयति किन्तु एतस्य ज्ञानं न भवति कः एकः प्रत्ययः तत्र कथ्यते यो वा परमप्रकृतेः विहितः परमप्रकृतिः कः गर्ग इति प्रकृतिः यतो हि गर्गस्य अनन्तरापत्रं गार्ग्यः इति भवति गर्गस्य गोत्रापत्रं गार्ग्यः इति भवति गर्गस्य युवापत्यं गार्ग्यायणः इति भवति इति एवं रूपेण तत्र स्वरूपं वर्तते तत्र न ज्ञायते कः एकः भवति यो वा परम प्रकृतेर्वा यो वा अनन्तरात् परम प्रकृते यः भवति या अनन्तर भवति परम प्रकृति इति विषयेपि तत्र पूर्वं कथितमासीत् यत् परम प्रकृति इति शब्दस्य कः अर्थः अत्र परम प्रकृतेः यथा पूर्वमुक्तमासीत् परम प्रकृति गर्गादि इत्येव परम प्रकृतिः गर्गादि यस्मात् कश्चन अन्यः प्रत्ययः नैव विहितः एवं भूता या प्रकृति सा परम प्रकृति उच्यते अतएव अत्र परम प्रकृतेः यः वा अनन्तरात् सः अनन्तरात् वा तात्पर्यं किमस्ति एतस्य एतद्विषये तत्र न ज्ञायते कः एको भवति यो वा परम प्रकृतेः वा अनन्तरात् यद्भाष्यग्रन्थः वर्तते तस्य विषये कैयटः कथयति तत्र न ज्ञायते इति रूपेण इति प्रतीकमादाय सः कथयति एकः सामान्येन उपादानात् विशेषस्य तत्र ज्ञानं न भवति इति अप्रातिपदिकत्वात् संदेह लक्षणम् अप्रामाण्यं प्रसक्तम् यदा सामान्येन उपादानात् तस्य विशेषस्य तत्र अनवगमः अर्थात् तस्य ज्ञानं न भवति इति अप्रतिपादकत्वात् संदेह लक्षणम् अप्रामाण्यं प्रसक्तम् अर्थात् संदेह एव तत्र अप्रामाणिकः वर्तते उत्पादयितरि तु अपत्ययुक्ते क्रमेण संबंध वीक्षायां गोत्र समुदाये प्रत्ययमाला प्रसंगे अर्थात अनंतरापत्यम अनंतरं गोत्रापत्यम पुनः अनंतरापत्यम पुनः गोत्रापत्यम रूपेण तत्र य इत्येषां तत्र प्रत्ययमाला प्रसंगस्य तत्र एकः एव भवति इत्युच्यमाने य एव परम प्रकृतेः प्राप्नोति स एव भवति नास्ति तत्र एक विशेष ज्ञान लक्षण दोषः अतः कश्चन दोषः एव नास्ति तत्र एतस्य नियामकत्वम् अपि न स्यात् नियमानुपत्तिश्च नियमश्च नोपद्यते प्रश्नः भवति किं कारणं कथं नियमः नोपद्यते उच्यते न हि एकस्मिन् अपत्ये अनेक प्रत्यय प्राप्तिः एकस्मिन् अपत्ये तत्र अनेक प्रत्ययस्य प्राप्तिरेव नास्ति यदा प्राप्तिरेव नास्ति तर्हि नियमः कथं स्यात् न हि एकस्मिन् अपत्ये अनेकः प्रत्ययः प्राप्नोति अर्थात् अनन्तरापत्ये तादृशः प्रत्ययः गोत्रापत्ये तादृशः प्रत्ययः पुनः अनन्तरापत्ये अन्यः प्रत्ययः पुनः गोत्रापत्ये अन्यः प्रत्ययः तो यः प्रत्ययः भवति सः तत्र एकस्मिन् अपत्ये भवति एकस्मिन् अपत्ये अनेक प्रत्यय प्रसंगः एव न भवति तो न एकस्मिन् अपत्ये अनेकः प्रत्ययः प्राप्नोति किं तर्हि उच्यते अपत्यांतरे शब्दान्तरात् प्रत्ययान्तर प्राप्ति अपत्यांतरे शब्दान्तरात् यतो हि यदा अनन्तरापत्ये भवति तदा इय प्रत्यय सति गार्गिः इति भवति गार्गिः इति तत्र शब्दान्तरं भवति अतः शब्दानान्तात् प्रत्यांतरर्थात् तस्मात् यह प्रत्ययस्य प्राप्तिः स्यात् पुनः तत्र अनन्तरापत्ये इय प्रत्ययस्य प्राप्तिः स्यात् अपत्यांतरे हि शब्दान्तरात् प्रत्ययान्तरं प्राप्नोति अर्थात् यथा इय प्रत्ययान्तः स शब्दान्तरः तस्मात् गोत्र प्रत्यांते तत्र यह भवति
स प्रत्ययान्तरः भवति अयन्तः यः गार्ग्य शब्दः तस्मात् पुनः अनन्तरापत्ये गार्ग्ये इति भवति। एवं रूपेण तत्र युवापत्ते फग प्राप्त होती। फगंतात इय इयंतात फग फगयो दाश दाश शतई दाश तई प्रत्यय माला प्राप्त होती। दाशत इत्यस्य शब्दस्य का किं तात्पर्य? दश अवयवाः यस्य समुदायस्य स समुदायः दशतयः समुदायः। संख्यावयवे तय प्रत्यय दशतयः। दशतयः दशतये भवः दाशतायी समुदायः। एवं रूपेण अनेक प्रत्यय प्रसंग प्रतिपादनम यत्र भवति तत्र नियमार्थम एतत् सूत्रं वर्तते। अत्र प्रश्नः भवति यतोहि अत्र प्रत्ययनियमः अर्थनियमः इति विषये पक्षद्वयं स्थापितम्। यत अत्र फगन्तात् इयन्तात् फग एवं रूपेण यः दशतै प्रत्ययमालः माला अत्र भवता दोषत्वेन उपस्थापिता तर्हि अयं दोषः कथमस्मिन् पक्षे वर्तते? उच्यते सर्वेषु अपत्ययुक्तेषु। सर्वेषु अपत्ययुक्तेषु अयं दोषः वर्तते। तत्र समादधाति सर्वेषु अपत्ययुक्तावन्न अयं दोषः वर्तते। सर्वेषु अपत्ययुक्तेषु सर्वतः उत्पत्त्या भवितव्यम्। तत्र नियमः उत्पन्नः भवति। सति नियमे अत्र दोषः न भवति। एकः एव प्रत्ययः स्यात्। उत्पादै तर्हि अपत्ययुक्ते अयं दोषः। यदा यः उत्पादयिता वर्तते यस्य तत् अपत्यमस्ति तस्य अपत्ययुक्ते तु अयं दोषः स्यात्। उत्पादयितरि तर्हि अपत्ययुक्ते न सर्वत्र उत्पत्त्या भवितव्यम्। तत्र नियमः न उपपद्यते। असत् नियमे एषः दोषः वर्तते। यदा उत्पादयितः उत्पादयितरि अपत्ययुक्तत्वं वर्तते तर्हि सर्वतः उत्पत्त्या न भवितव्यम्। कस्मादेव तत्र प्रत्यासात् तत्र नियमस्य प्रयोजनो अस्ति। नियमो नोत्पद्यते। असत् नियमे एष दोषः स्यात् इति तात्पर्यम्। अत्र कश्चन विचारः भगवता भाष्यकारस्य यद् विद्यते तस्य उपरि कैयटः कथयति। पूर्वं तु भाष्यपङ्क्तिं स्मरति। कथमस्मिन् पक्षे अयं दोषः सर्वेषु अपत्ययुक्तेषु एवं रूपेण सम्पूर्णः भाष्यः सम्पूर्णभाष्यग्रन्थः अपत्यं समुदायश्चेत् इति यावत् अत्र कथितः वर्तते। तत्र उत्पादय तर्हि अपत्युक्ते दोष उत्पादय तर्हि अपत्युक्ते न सर्वथा भवितव्यं। तत्र नियमः न उत्पद्यते। एवं असत् नियमे एष दोषः एव रूपेण यः भाष्यग्रन्थः। अनन्तरं यः भाष्यग्रन्थः वर्तते उत्पादयितरि चापत्ययुक्ते न दोषः कथम् अपत्यं समुदायश्चेत्। एवं रूपेण यः ग्रन्थः अत्र वर्तते सः ग्रन्थः एव पक्षपरिहारेण अत्र दोषपरिहारात् इत्येव उच्यते। किन्तु एतस्य भाष्यस्य मुख्यं तात्पर्यमस्ति इति विषये कैयटः कथयति। अस्य अयम् अर्थः इत्यनेन कैयटः कथयति यदा सर्वे अपत्येन युज्यन्ते अर्थात् सर्वे प्रत्ययाः अपत्येन युज्यन्ते तदा एकस्मिन्नेव गोत्रापत्ये अत्र गर्ग गार्गि गार्गेभ्यः पर्यायेण अपत्यापत्यवत् संबंध विवक्षायां प्रत्यय प्रसंगः स्यात्।
कदाचित गर्ग शब्दार्थ जाते गार्गी शब्दार्थ जाते गार्गी शब्दार्थ अत्र तदा गर्ग शब्दात् प्रत्यय उत्पद्यते तदा एक एव गोत्र प्रत्यय प्रत्ययः भवति इति तात्पर्य। अर्थात गर्गस्य गोत्रापत्यम गार्ग्यः सः जातः पुनः गार्ग्य शब्दात् तत्र गोत्रापत्य विषय कस्य अन्यः प्रत्ययः न भवति इत्यर्थः। एवं एतस्य तात्पर्यम्। यदा तत्र गर्ग शब्दात् प्रत्ययः उत्पद्यते तदा एक एव गोत्राप्रत्यय प्रत्ययः भवति अन्यः प्रत्ययः न भवति गोत्र विषय। युवापत्ययः गर्गस्य गोत्रापत्यम गार्ग्यः इति भवति पुनः गार्ग्यस्य गोत्रापत्यम गार्ग्यः इति न भवति तत्र गार्ग्यः एव अयं शब्दः तद्रूप अन्यः प्रत्ययः भवत्येव न युवापत्ये भवति गार्ग्यस्य गोत्र युवापत्यम गार्ग्याण इति भवति तात्पर्यम्। तो गर्ग गार्ग्य पर्यायेण अपत्यापत्यवत् संबंध विवक्षाम अपत्यापत्यवत् संबंध विवक्षायाम अत्र गर्ग शब्दात् गार्ग शब्दात् प्रत्योत्पत्ति प्रसंगः भवति। तत्र यदा गर्ग शब्दात् प्रत्ययः उत्पद्यते तदा एकः एव गोत्र प्रत्ययः भवति अन्यः प्रत्ययः न भवति सूत्रस्य तात्पर्यम्। यदि तु गार्ग्य शब्दाभ्याम् उत्पद्यते तथा पूर्वस्मिन् स्थिते परस्य उत्पादनात् अनेकः प्रत्ययः कृतः स्यात्। अर्थात यदा तु गार्गी शब्दः यह प्रत्यांतः गार्ग शब्दः यह प्रत्यांतः गार्ग्य शब्दाभ्याम यदा उत्पद्यते तदा पूर्वस्मिन् स्थिते परस्य उत्पादनात् अनेकः प्रत्ययः कृतः स्यात्। तस्मात् अनेक प्रत्यय निवारणाय अपि अत्र गोत्रे एकः एव भवति अन्यः न भवति इति अनेन सम्पाद्यते अनेन सूत्रेण। तेन गर्ग शब्दादेव उत्पत्तिः अनुज्ञाता भवति। गर्ग शब्दादेव गोत्रापत्ये सति गार्ग्यः इति शब्दः पुनः गोत्रापत्ये गार्ग शब्दात् कश्चन अन्यः प्रत्ययः न भवति इत्यर्थः इति नियमः भवति। तेन गर्ग शब्दादेव उत्पत्तिः अनुज्ञाता भवति। यदा तु उत्पादयिता एव अपत्येन उच्यते इति पक्षः गोत्र शब्देन च एकमेव अपत्यम उच्यते तदा उत्पादयितुः एकः एव प्रत्ययः प्राप्नोति इति नियन्तव्यस्य अभावात् नियमः न उत्पद्येत इति अपत्यय परंपरा विवक्षायां प्रत्ययमाला प्रसंगस्य दोषः आपतति एव इति तत्र प्रतिपादितं कैयटेन। उत्पादयति च आपत्तियुक्तेन अयं दोषः कथं न भवति दोषः अत्र विषये एका कारिका कथिता वर्तते। अपत्यम समुदायश्चेत् नियमः अत्र विवक्षितः। अपत्यम समुदायश्चेत् भवति तर्हि नियमः अत्र समीक्षितः वर्तते। तस्मिन् सुबहवः प्राप्ताः तत्र अनेके प्रत्ययाः प्राप्ताः भवन्ति यथा इय प्रत्ययः पुनः फग् प्रत्ययः पुनः क्रिय प्रत्यय रूपेण तत्र प्रत्ययमाला प्रसंगः बहवः सुबहवः प्राप्ताः अस्य नियमः अस्य भविष्यति अस्य नियमः भवति। अर्थात् गोत्र एकः एव प्रत्ययः भवति। अपत्यम् इत्यनेन सर्वोपक्वादि पितृकम् अपत्यं समीक्षितं तस्मिंषु बहवः प्रत्ययाः प्राप्ताः भवन्ति तत्र नियमः अस्य भवति गोत्रे एकः एव प्रत्ययः भवति। अर्थात् अपत्य शब्देन अपत्य सामान्य वाचिना अपि प्रकरणवशात् गोत्रापत्यमेव अत्र उच्यते। तेन अयम् अर्थः गोत्र शब्देन गोत्र समुदायः अभिधीयते। अवयव धर्मेण समुदायस्य गोत्रस्य गोत्र व्यवहारः भवति। अन्ये तत्र केचन विचारकाः कथयन्ति अपत्यं पौत्र प्रभृति गोत्रम् इत्यत्र अपत्य शब्देन क्रिया शब्देन समुदायः कथ्यते तस्यैव समुदायस्य त्रिगोत्र संज्ञा भवति। क्वचित्तु अवयव मात्रेपि गोत्र शब्दस्य प्रयोगः भवति। समुदायेषु यतोहि तत्र नियमः वर्तते समुदायेषु प्रवृत्ताः शब्दाः अवयवेषु अपि वर्त्यन्ते इति न्यायः वर्तते। तेन एको गोत्र इत्यस्य तत्र अर्थः अयं सम्पद्यते। पौत्र प्रभृति अपत्य परंपरा विवक्षायां प्रत्ययमाला प्रसंगे एकः एव प्रत्ययः कर्तव्यः न अनेकः प्रत्ययः कर्तव्यः इति एतत् सूत्रस्य तात्पर्यमायाति। तेन परं प्रकृतेः सम्बन्धाश्रयेण
अत्र अपत्यापत्यवत् संबंध विवक्षायाम् अत्र प्रत्ययः कर्तव्यः इत्यावतेन गर्गादिभ्यो य इति सूत्रेण गर्गस्य गोत्रापत्यम् इत्यस्मिन् अर्थे केवलं य प्रत्ययः भवति, अन्ये प्रत्ययः तत्र न भवन्ति इत्यर्थः। एवं भूतः विचारः कश्चन भगवता भाष्यकारेण कैयटेन च विहितः वर्तते। अत्र अग्रे भाष्यकारः कथयति यदप्युच्यते स्त्रियां च नियमः, अग्रे तत्र उच्यते स्त्रियां च अनियमः, स्त्रियं विषये अत्र नियमः न भवति। एवं वक्ष्यामि गोत्राद्यूनि प्रत्ययः भवति स्त्रियां न। गोत्र प्रत्ययान्तात् युवापत्ये तत्र प्रत्ययः भवति, किन्तु सूत्रं वर्तते यञोश्च इति सूत्रेण तत्र फक् प्रत्ययः भवति, स्त्रियां न भवति। एवमपि स्त्रिया युवत्या अभिधानं न प्राप्नोति। यदा इत्थम् उच्यते तर्हि युवसंज्ञा गोत्रसंज्ञायाः बाधात् अत्र युवत्याः अभिधानं न प्राप्नोति। तत्र समाधानम् उच्यते एवं तर्हि एवं वक्ष्यामि गोत्रादीयूनि प्रत्ययः भवति, किन्तु ततः स्त्रियां तस्य लुक् भवति। लुक् स्त्रियाम् इति सूत्रं वर्तते, लुक्स् इति स्यात्। तेन गारशब्दात् फकः लुकि कृते ययाश्रयं तत्र उपद्वयं स्यात्। एवम् अत्र विचारः जायते। अग्रे तावत् भाष्यकारः पुनः विचारयति इह उत्पादयितरि अपत्ययुक्ते प्रत्ययान्तात् प्रतिषेधो वक्तव्यः। अर्थात उत्पादयितरि अपत्ययुक्ते प्रत्ययान्तात् प्रतिषेधः। अनन्तरापत्य प्रत्ययान्तात् तत्र यः आदेशः न भवति गर्गादिभ्यो इति सूत्रेण, अपि तु परम प्रकृतेः उत्पत्तिः वक्तव्यः। अर्थात गर्गस्य अनन्तरापत्यं गार्गिः। एवं रूपेण गार्गी शब्दात् इयन्तात् अत्र गर्गादिभ्यो इति यः प्रत्ययः न भवति, अभी तो परम प्रकृते उत्पत्ति वक्तव्य, अर्थात गर्ग शब्दादेव अत्र गोत्र प्रत्ययः भवति। सर्वेषु प्रत्ययुक्तेषु प्रत्ययान्तात् प्रतिषेधः वक्तव्यः इति तात्पर्यम्। अग्रे तावत् उच्यते तस्मात् प्रतिषेधः वक्तव्यः, न अपत्यात् इत्येव वक्तव्यं। तेन अपत्य प्रत्ययान्तात् अपत्ये प्रत्ययः न भवति इत्यर्थः इति एतस्य तात्पर्यं वर्तते। अग्रे तावत् अन्यः विचारः अत्र प्रस्तूयते। संज्ञाकरिण्यो वा प्रत्ययोत्पत्तिः अथवा संज्ञाकारिभ्यः प्रत्ययोत्पत्तिर्वक्तव्यः। संज्ञाकारिभ्यः इत्यस्य किं तात्पर्यम्? कुलव्यपदेश हेतवः आदिपुरुषाः संज्ञाकारिणः उच्यन्ते। संज्ञाकारिभ्यो वा प्रत्ययोत्पत्तिः। कुलव्यपदेश हेतवः अर्थात यस्य नामना कुलस्य अभिधानं भवति, यथा रघुवंशकुलम् इक्ष्वाकुकुलम् एवं रूपेण तत्र संज्ञाकारिभ्यः अत्र विचारः भवति। यतोहि ते कुल विपदेश हेतवः आदि पुरुषाः संज्ञाकारिणः कथ्यन्ते, तेभ्यः अत्र प्रत्योत्पत्ति वक्तव्य। यथा एवं औपगवी माणविका अनुसृजनात् इति अत्र ईकारः न प्राप्नोति। मा भूदेवम् अणयो अनुपसर्जनम् इति एवं रूपेण तत्र विचारणा स्यात्। अनन्तात् अनुपसर्जनात् इत्येव एव रूपेण भविष्यति। उच्यते नैवं शक्यम्, अत्र एव न वक्तुं शक्यते। कथं न वक्तुं शक्यते? कुत्र दोषः उच्यते? इहि दोषः स्यात्। काशकृत्स्निना प्रोक्ता मीमांसा काशकृत्स्नी इति भवति। ताम अधीते काशकृत्स्ना ब्राह्मणी। अत्र अनन्तात् अत्र ङीप प्रत्ययः भवति। ङीप प्रसज्यते। उच्यते नैष दोषः अध्येत्राभिधेयायाम् अणः ईकारेण भवितव्यम्
अविधेत्र्याम अविधेयायाम यदा अविधेत्री अध्येत्री तत्र विवक्षिता भवति तत्र अण प्रत्ययान्तात् अत्र ङीव प्रत्यय कृते सति तादृशं रूपं सम्पद्यते यश्चाध्येत्र्याम अविधेयायाम अण लुप्तः स तस्य लोपः भवति यश्च श्रूयते उत्पन्नः तस्मात् इकारः कृत्वा इति पुनः तस्य स्वरूपं न भवति एव रूपेण विचारितम् अग्रे तावत् मा भूदेवं वृद्धिनिमित्तस्य इत्येवं भविष्यति यस्तर्हि न वृद्धि निमित्तं गुलोचुकायनी माणविका भार्या अस्य गुरुचुकायनी भार्या इत्यादिषु स्थलेषु तत्र दोषः उद्भावनीयः एव रूपेण अत्र विचारः वर्तते। तत्र यद्यपि तस्मात् स्त्रिया युवत्या युवसंज्ञैव पर्युदस्तव्या तस्याश्च पर्युदस्तायां गोत्रप्रत्यान्तम् एतद् यूनि वर्तते। तस्मात् स्त्रिया युवत्या युवसंज्ञैव पर्युदास्तव्य युवसंज्ञायाः एव तत्र पर्युदाशः करणीयः निषेधः करणीयः तस्याः पर्युदस्तायां यदा तस्य युवसंज्ञायाः पर्युदाशः भवति निषेधः भवति तो गोत्रप्रत्यान्तादेव गोत्रप्रत्यान्तम् एतत् यूनि वर्तते अत्र गोत्रप्रत्यान्तम् अपि यूनि स्यात् यतो हि यस्य शिष्यते सर्वज्ञानार्थाभिधायी तर्हि तस्य उभयस्य अपि अत्र दोषप्रशमनं जायते ज्ञानमपि तथा भवति। एवं उच्यते यदि संज्ञाकारी प्रत्योत्पत्ति उच्यते कथं गार्ग्याणः वास्यायन संज्ञाकारिभ्यः गार्ग्याणः वास्यायन कथं स्यात् उच्यते गोत्राद् यूनीनि च अर्थात् गोत्र प्रत्यान्तात् युवापत्ये अर्थाः तत्र प्रत्ययः भवन्ति गोत्राद् यूनि तत्र जात्यादि निवृत्त्यर्थं तथा जात्यादि अर्थे तच्च अवश्यं संज्ञाकारी ग्रहणं कर्तव्यं किं प्रयोजनं जात्यादि निवृत्तं अर्थात् जात्यादिभ्यः उत्पत्तिर्न भवेत् इति कृत्वा तथा करणीयम्। जातिर्न वर्तते संख्या न वर्तते सर्वनाम न वर्तते जातिर्न वर्तते काकस्य अपत्यम अत्र काकस्य जातिः कुर्रस्य च अपत्यम इत्यत्र तस्य निषेधः संख्या न वर्तते नवानाम अपत्यम दशानाम अपत्यम सर्वनाम न वर्तते सर्वेषाम अपत्यम विशेषाम अपत्यम एव रूपेण एतेषां तत्र अपत्यस्य सम्बन्धः न भवति। अग्रे तावत् पुनः विचारयति यत्तावदुच्यते जातिर्न वर्तते काकस्य अपत्यम कुर्रस्य अपत्यम इति येनैव हेतुना एकः काकः तेनैव हेतुना द्वितीयश्च तृतीयश्च काको भविष्यति। यदपुच्यते संख्या न वर्तते नवानाम अपत्यम दशानाम अपत्यम इति संख्या इयम् अपत्य अपेक्ष संख्यां प्रवर्तते तत्सापेक्षं सापेक्षं च असमर्थं भवति इति असामर्थ्यात् अत्र न भविष्यति। पुनः यदि पिछे सर्वनाम न वर्तते सर्वेषाम् अपत्यं विश्वेषाम् अपत्यम् इति कथं तत्र आसीत् उच्यते निर्देशमपि निर्देशः प्रवर्तते निर्देशस्य निर्देशः प्रवर्तते एवं तत्र अस्माभिः ज्ञातम्। एवं अत्र निर्देशमपि निर्देशः प्रवर्तते तत्सापेक्षं सापेक्षम् असमर्थं भवति असमर्थवत्तात् भविष्यति तात्पर्यं ज्ञातम्। अग्रे तावत् एतेषां प्रयोजनानां निराकरणम् उच्यते येनैव हेतुना एकः काकः तेनैव हेतुना द्वितीयश्च तृतीयश्च काको भविष्यति। अर्थात् काकस्य हेतु विषये अत्र विचारः प्रवर्तते येनैव हेतुना एकः काकः एकः काकः येनैव हेतुना संजातः तृतीयस्य तृतीयस्य काकोऽपि तथैव येनैव हेतुना भविष्यति अत्र न कश्चन भिन्नः विचारः वर्तते। कथं नैतद्विवदामहे काको न काकः अयं काकः काकः नास्ति तत्र विवादः न वर्तते। किं वर्तते तर्हि विवादः येनैव हेतुना एतद्वाक्यं भवति काकस्य अपत्यं कुर्रस्य अपत्यम् इति तेनैव हेतुना अत्र वृत्तिः अपि प्राप्नोति अर्थात् तद्वृत्तिः प्रतिप्रत्ययः अपि प्राप्नोति। यदप्युच्यते संख्याम् अपेक्ष संख्या प्रवर्तते तत्र सापेक्षं वर्तते संख्या विषयः सापेक्षं च असमर्थवत् भवति असमर्थस्य सत्त्वात् तत्र कार्यप्रवृत्तिर्न स्यात्। उच्यते भवति वैकस्य विच्छिदार्थत्वात् प्रकरणात् वा
अपेक्षम निर्ज्ञातम अर्थात कस्यचिदर्थस्य कस्यचिदर्थात् प्रकरणात् वा अपेक्षम अनिर्ज्ञातम कदाचित भवितुमर्हति यदा निर्ज्ञातम तदा वृत्ति प्राप्नोति अर्थात यदा अनिर्ज्ञातम तदा वृत्तिरेव भवति इत्यर्थः भवति वै कस्यचिदर्थस्य प्रकरणात् वा अपेक्षम निर्ज्ञातम यदा निर्ज्ञातम तदा तत्र वृत्ति प्राप्नोति तो वृत्तिरपि इत्यस्य तात्पर्यं तावत् उच्यते यदा वै यदा वै तत्र एवं येनैव हेतुना एतद् वाक्यं भवति काकस्य अपत्यं गुरुरस्य अपत्येन हेतुना वृत्तिर्भवति यद्यप्युच्यते संख्येयम् अपेक्ष संख्यापूर्वक तत्सापेक्षं सापेक्षं च असमर्थं भवति भवति वै कस्यचिदार्थात् प्रकरणात् वा अपेक्षं निर्ज्ञातं यदा निर्ज्ञातं तदा वृष्टिः प्राप्नोति यद्यप्युच्यते सर्वेषाम् अपत्यं विश्वेषाम् अपत्यम् इति निर्देश्यम् अपेक्ष निर्देशः प्रवर्धते तत्सापेक्षम् अत्र सापेक्षं भवति असच असमर्थे भवति एवं रूपेण अत्र विचारः अग्रे तावत् विचारः भवति वै कस्यचिदार्थात् प्रकरणात् वा अपेक्षं निर्ज्ञातं यदा निर्ज्ञातं भवति तदा वृत्तिः प्राप्नोति अर्थात् वृत्ति विषये तत्र ज्ञानं तथा अपेक्षितं वर्तते एवं रूपेण अत्र विचारः कश्चन कृतः वर्तते अग्रे तावत् अत्र भाष्यकारः विचारयति किं विचारयति भाष्यकारः एवं तर्हि अनभिधानात् जात्यादिभ्यः उत्पत्तिर्न भविष्यति यद्यपि उत्पत्तिः तु भवितुमर्हति किन्तु अत्र जाति संख्या सर्वनाम जाति संख्या सर्वनामभ्यः अत्र वृत्तिर्न भविष्यति इत्यर्थः अतः अनभिधानात् जात्यादिभ्यः उत्पत्तिर्न भविष्यति तच्च अवश्यम अविधानम आश्रयितव्यम् तच्च अविधानम अवश्यमेव आश्रयितव्यं वर्तते तच्च अनभिधानम तच्च अवश्यम अविधानम आश्रयितव्यं क्रियमाणेपि संज्ञा कार्यग्रहणे यत्र जात्यादिभ्यः उत्पद्यमाने प्रत्ययेन अर्थस्य विधानं भवति तत्र उत्पत्तिः तच्च अवश्यम अभिधान अनभिधानम आश्रयितव्यं क्रियमाणेपि संज्ञाकारी ग्रहणे यत्र संज्ञाकारी ग्रहणं भवति यत्र जात्यादिभ्यः उत्पद्यमाने प्रत्ययेन अर्थस्य विधानं भवति तत् भवति तत्र उत्पत्तिः किन्तु अन्यत्र न भवति यथा कुतश्चरति मायूरिः केन कापञ्जलिः कृशः आहेयेन च दृष्टस्य पाञ्चिः सुतसमः मतः अत्र कुतश्चरति मायुरिः यत्र मायुरिः इत्यत्र प्रत्ययः कृतः वर्तते येन केन कापञ्जलिः कृशः अत्र कापञ्जलिः इति प्रयोगः वर्तते एवं आहेयेन इति अहिति शब्देन तत्र प्रत्ययस्य आहेयेन इति प्रत्ययः वर्तते एवं पंच इति शब्दात् पाञ्चिः सुतसमो भवमतः एवं रूपेण एवं तदा तादायनिः यादायनिः कैमायनिः इति अत्र एवं रूपेण जातिवाचात् मयूरी कपिंजल अहि शब्दात् तत्र कृतः वर्तते एवं संख्यावाचकात् शब्दात् पंच इति शब्दात् कृतः वर्तते एवं तत् शब्दात् यत् शब्दात् किम शब्दात् अत्र प्रत्ययः वर्तते उदीचां वृद्धात् अत्र तत् यद् किम शब्दात् अत्र फिय प्रत्ययः पंच शब्दात् बहुवादिभ्यस् इति सूत्रेण अत्र इय प्रत्ययः एवं अहे रपत्यम इत्यने इतश्चानीयः इत्यनेन अत्र ढक प्रत्ययः एवं रूपेण एते प्रत्ययाः विहिताः भवन्ति यत्र आवश्यकं वर्तते अन्यत्र एतेषाम् अनभिधानं वर्तते एतद् विषये सिद्धान्ततया भाष्यकारः प्रतिपादयति तदेतत् अनन्यार्थं संज्ञाकार्यग्रहणं कर्तव्यं प्रत्ययान्ताद्वा प्रतिषेधो वक्तव्यः अनन्यार्थं यत्र तस्यैव विषयस्य प्रतिपादनं वर्तते तस्य तदर्थमेव केवलम् अन्यस्य विषये तस्य ग्रहणं न भवति प्रत्ययान्तात् प्रतिषेधः वक्तव्यः उभयं न कर्तव्यम्
गोत्रग्रहण न करिष्यते एकः अपत्यः प्रत्ययः भविष्यति। गोत्रग्रहण न करिष्यते अर्थात उभयं ग्रहण न कर्तव्यम्, केवलम् एकः इति उच्यते। गोत्रप्रत्यय न करिष्यते एकः अपत्यः प्रत्ययः भवति इत्यर्थः। यदि चेदानीम् अप्रत्ययान्तादपि प्रत्ययः स्यात् न एकः अपत्ये प्रत्ययः कृतः स्यात्। यदि गोत्रग्रहणं न क्रियते गार्ग्याणः इति इत्यस्य वात्स्यायन इत्यस्य कथं स्यात्, यतोहि यत्र तु युवापत्य विषये तत्र प्रक् प्रत्ययः भवति। उच्यते वक्तव्यमेतत् गोत्राद् यूनि अस्त्रियम्, अर्थात गोत्र प्रत्ययान्तात् यूनि इति अर्थात युवापत्ये तत्र प्रत्ययः भवति, किन्तु स्त्री भिन्नार्थ विषये। अथापि गोत्रग्रहणं क्रियते, अतः अत्र गोत्रग्रहणं करणीयम्। एवमपि यत्र दोषः न भवति, न एकग्रहणेन प्रत्ययः अभिसम्बध्यते, एको गोत्रे प्रत्ययः भवति, अर्थात गोत्रे एकः प्रत्ययः भवति इत्येव तत्र नियमः क्रियते। तर्हि नियमः कीदृशः भवति? प्रकृतिः अत्र अभिसम्बध्यते। एका प्रकृतिः गोत्रप्रत्ययम् उत्पादयति। एका प्रकृतिः गोत्रप्रत्ययम् उदयाति। यदि च इदानीं प्रत्ययान्तादपि प्रत्ययः स्यात् नैका प्रकृतिः गोत्रे प्रत्ययम् उत्पादयेत्। एवं रूपेण तत्र एकः गोत्रे प्रत्ययः भवति, प्रकृति इत्यस्य विषये तत्र एका प्रकृतिः गोत्र प्रत्ययम् उत्पादयति तात्पर्यम् आयाति। अथवा अस्थाने अयं यत्नः क्रियते, अर्थात अत्र उचित स्थाने अयं यत्नः नास्ति। न हि इदं लोकात् भिद्यते, अर्थात अत्र लोकात् कश्चित् भेदः नास्ति। लोके संख्यां प्रवर्तमानाम् उपाचरन्ति एकः इति प्रथमः इति। तो यावद् ब्रूयात् प्रथमः गोत्रे प्रत्ययम् उत्पादयति तावद् एको गोत्रे इति तात्पर्यम्। अर्थात एकः इति प्रथमः, अर्थात गोत्र विषये प्रथमः एव प्रत्ययः क्रियते, अन्य प्रत्ययः न भवन्ति इत्यर्थः इति। एवं रूपेण भूयान् विचारः एको गोत्रे इति शब्दे इति सूत्रे भगवता भाष्यकारेण विहितः। अत्र एतस्य सूत्रस्य व्याख्यानमपि अत्रैव सम्पद्यते। अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।